भद्रन्नो अपिवातय मनः ओम शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं वस्केमाक्षभिर्यजत्राः स्तष्टवागमसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्तिरगिन्द्रो वृद्धस्रवाः स्वस्तिरपूषा विश्ववेदाः स्वस्तिरस्तार्क्ष्यो अरिष्टनेमिः स्वस्तिरो बृहस्पतिर्दधातु ओम शान्तिः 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 ओम यश्चन्ददा वृषभो विश्वरूपः छन्दोभ्यो ध्यवतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूजातं शरीरं मे विदर्शनौ जिह्वा मे पदमत्तमा कर्णाभ्यां भूरिविश्रवं ब्रह्मणकोशोदमेधजापहितः श्रुतं मे गोपाय ओम शान्तिः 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 आवहन्ति वितन्वाना कुर्वाणा चीरवात्मनः मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावः लोमशां पशुभिः सह स्वाहा ओम शान्तिः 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 अहं वृक्षस्य वेदिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजनीव स्वमृतमस्मि स्वमेधामृतोक्षितः इत्यत्र शङ्कोर्वेदानवचनम् ओम शान्तिः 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 षण्णो मित्रश्चं वरुणः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि रतं वदिष्यामि तन्मामवतो तद्वक्तारमवतो अवतु माम् अवत वक्तारम् ओम शान्तिः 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 सहनाववतो सहनौ भुनक्तु सह वीर्यं करवावहै तावदेतमस्तु मा विद्विषावहै ओम शान्तिः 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 ओम ओहा ओहा ओ अहमन्नमहमन्नमहमन्नम् अहमन्नादो ओहमन्नादो ओहमन्नादः अहग्गुश्लोककृतः गुश्लोककृतः गुश्लोककृत अहमस्मि प्रथमजारतास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो मा ददाति स जिदेव मावः अहमन्नमन्नमदन्तमात्मि अहं विश्वं भुवनमभ्यभवां सुवर्णज्योतिः ओम शान्तिः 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 अस्य श्रीचण्डीकवतस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं नवान्नो मन्त्रशक्तिः दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ओम नमश्चण्डिकायै ओम मार्कण्डेय उवाच ओम यद्गुह्यं परमल्लोके सर्वरक्षाकरण्डुना यन्नकस्य च दाख्यातुं तन्मे ब्रूहि पितामह ब्रह्मोवाच एतानि नामानि ब्रह्मणैव महात्मना हद्यनादक्षमानश्च शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः ततेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयन्न हि यैस्तु भक्त्या स्फुटा नूनं तेषां वृद्धिप्रदायते प्रेतसंस्था तु चामुण्डा वाराही महिषासुरा ऐन्द्रीकृतसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिता दुष्यन्ते रथमारूढा देव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं फलं च मुसलायुधं खेटकं तोमरं चैव परुषं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्ग्यायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीर्थं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षत मामैन्द्री आग्नेयामग्निदेवता दक्षिणे रक्षवाराही नैऋत्यां खड्गधारिणी प्रदीच्यां वारणे रक्षेद्वायव्यां मृगवाहिनी रक्षेतु दीच्यां कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे ततस्तात् वैष्णवी तथा एवं दशजो रक्षेत् चामुण्डा शववाहना जया मे जागतस्थात् विदयास्थात् पृष्ठतः दक्षिणे चापराजिता शिखामुद्योतने रक्षे उमामूर्धे व्यवस्थिता बालाधरी ललाटे भरो रक्षे यशस्विनी त्रिनेत्राजभर्वोर्मध्ये जमघण्टा जनासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलोकालिका रक्षेत् कर्णमूले तुषाङ्करी नासिकायां सुगन्धादुत्तरोष्ठे च चिच्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षत कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके
कामाक्षी च मुखं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पुष्टवंशे धनुद्धरी नीलग्रीवाभयकण्ठे नलिकां नलकोपरि खड्गधारिण्युभौ स्कन्धौ बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखां शूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदयं ललिता देवी उदरे शूलधारिणी नाभिं च कामनी रक्षेत् गुच्छं गुच्छेश्वरी तथा भूतनाथा च मेढ्यं च भूरू महिषवासिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला प्रोक्ता जानमध्ये विनायकी गुल्फयोर्नारसिंही पादपृष्ठे वितौचसी पादाङ्गुली श्रीधरी पादाधस्थलवासिनी नखां दंष्टाङ्गराली शकेशाञ्चैवोर्ध्वकेशिनी रोमकोपेशु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थमेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च भुवनेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यान समानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्रान् मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेर्महालक्ष्मीः भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् विजया सर्वतस्थिता रक्षाहीनं तुजस्थानं वज्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमे कन्न गच्छेत् यदि चेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विदयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यवतलं प्राप्स्यते भूतले पमानु गर्भजो जायते वर्चः सङ्ग्रामेष्वपराजितः त्रैलोक्ये भवेत् पूज्यः कवचेनावृतः पुमान् यदं तु देव्या कवचं देवानामभिदुर्लभम् त्रिसंध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोक्ये चापराजितः जीवेत् वर्षशतं साग्रमपमुच्युतवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चापि कृत्रिमं वापि यद्विषम् अभिजातानि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चेव जलजाश्चोपदेशिकाः सहजा कुलजा माला ढाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्पाण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृततं स्थिते मानोन्नतिर्भवेत्राग्रस्थेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा च कवचं पुरा यावद्भूमण्डलं दत्ते सशैलवरकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सरेर्विदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः इति देव्याः कवचं जगदम्बार्पणमस्तु अस्य श्री अर्गला स्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् श्री महालक्ष्मीर्देवता मन्त्रोदिता देव्यो बीजं नवान्नो मन्त्रशक्तिः श्री सप्तशती मन्त्रस्तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोग ओं नमश्चिण्डिकायै मार्कण्डेय उवाच जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते मधुकैटभ विद्रा विविधात्व वरदे नमः रूपं देहि जयं देहि यशो देहि द्विजो देहि महिषासुर नन्नाश विधात्रि वरदे नमः रूपं देहि जयं देहि वंदितांघ्रियुगे देवी देवी सौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विजो देहि रक्तबीजपते देवी चण्डपुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो देहि अचिन्त्य रूप झजते सर्वशत्रु विनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो देहि नतेभ्यः सर्वदा भक्त्या चण्डिके प्रणदाय मे रूपं देहि जयं देहि यशो देहि द्विजो देहि स्तवभ्यो भक्तिपूर्वं तां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विजो देहि चण्डिके सततं ये त्वामर्चयन्ति भक्तितः रूपं देहि जयं देहि यशो देहि द्विजो देहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखं रूपं देहि जयं देहि यशो देहि द्विजो देहि विदेहि द्विषदां नाशं विधेहि फलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्विजो देहि विधेहि देवि कल्याणं विधेहि विपुलां श्रियं रूपं देहि जयं देहि यशो देहि द्विजो देहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं मां कुरु रूपं देहि जयं देहि यशो
देहि द्विजोदेहि प्रचंड दैत्य तत्पग्धे चंडिके प्रणताजमे रूपं देहि जयं देहि यशो देहि द्विजोदेहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजोदेहि कृष्णेन संस्तुते देवी शश्वतभक्त्या तथाम्बिके रूपेण रूपं देहि जयं देहि यशो देहि द्विजोदेहि हिमाचल सुतानाथ पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजोदेहि सुरासुर शिरोरत्न निर्घुष्ट करणेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विजोदेहि इंद्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विजोदेहि देवी प्रचंड दुर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विजोदेहि देवी भक्तजनोद्दाम दत्तानंदोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विजोदेहि पत्रीं मनोरमां देहि मनोवृत्तानुसारिणी तारिणीं दुर्ग संसार सागरस्य कुलोद्भवां इदं स्तोत्रं पठित्वा महास्तोत्रं पठेन्नरः वरमा प्रोति संपदः जय जय श्री मार्कंडेय पुराणे देव्यार्कला स्तोत्रं जगदम्बार्पणमस्तु अस्य श्री कीलक स्तोत्र मंत्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता मंत्रोदिता देव्यो बीजं नवान्नो मंत्रशक्तिः श्री सप्तशती मंत्रस्तत्त्वं श्री जगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ओम नमश्चिण्डिकायै ऋषिरुवाच विशुद्ध ज्ञान देहाय त्रिवेदी ज्ञानचक्षुषे श्रेय प्राप्ति निमित्त नमस्सोमार्थधारिणे सर्ववेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यं चिच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विनाजाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्रान्यपि सेत्स्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेव विदं शुभं स्तोत्रं वैचिण्डिकायास्तच्च गुप्तं चकारसः समाप्त्यन्नत पुण्यस्य यथावन्निजन्द्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वाचुदर्तश्यामष्टम्यां वा समाहितः ददाति प्रतिगुह्णा जनान्यथैषा प्रसीदति यत्थवरूपेण कीलेन महादेवेन कीलितं योनिश्कीलां विधायेनां नित्यं जपतस्फुटं सचिद्धः सगणस्वोऽपि गन्धर्वो जायते वने तथैवाप्यडदस्तश्च भयं क्वापहि जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुरुवीतः कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादिति यत्किञ्चित् दृश्यते नटनाजने तत्सर्वं मितं शुभं शनैस्त्वजप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव तदप्राप्यतः प्रारभ्यमेव ततो ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सानकिञ्जनैः भगवत्याः कीलकं जगदम्बार्पणमस्तु कुशिक ऋषिः गायत्री छन्दः रात्रिर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठादो जपे विनियोगः ओम रात्रिव्यक्षदायति पुरुत्रा देव्या क्षभिः विश्वाधिश्रियोदिता पूर्वप्रामर्त्या निवतो देव्यो उद्वतः ज्योतिषा बाधते तमाः निरस्वसारमस्तुतोषसं देव्या यदि अपेदुहासते तमाः सानो अद्य यस्या वयं नितेयामन्न विक्ष्महि वृक्षेण वसतिं वयाः निग्रामासो अवीक्षत निपत्वन्तो निपक्षिणाः निस्येनासश्चिदर्थिनः यावया वृक्षा अमृतं यवयस्ते नमो ऊर्मे अथानः सुतरा भव उपमाते विषत्तमः कृष्टं व्यक्तमस्थिता उषारडेव जातया उपाते गायिवाकरं वृणीष्वतु हि तर्दिवः रात्रिसूक्तं जगदम्बार्पणमस्तु अस्य श्री सप्तशती स्तोत्रमाला मन्त्रराजस्य ब्रह्म विष्णुरुद्रा ऋषयः गायित्यष्टविंशच्छन्दांसि सरस्वत्यो देवता रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि नन्दा शाकम्भरी भीमा शक्तयः सूर्यास्तत्वानि अर्घ्यजुस्सामवेदाध्यानानि श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे एकादशन्यासे विनियोगः ओम खड्गिनी शूलिनी घोरा गजनी चक्रिणी तथा शंखिनी चापनी बाणभुषण्डी परिगाजिता सौम्या सौम्यधरा सौम्येभ्यः स्वतसुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् तत्त्वाखिलात्मके तस्य सर्वस्य या शक्तिस्का सात्वं स्तूयते मया यया त्वया जगत्सृष्टा जगत्पात्तित्यजो जगतो
శ్రీమన్నారాయణో సౌమిద్రావశుండే తక్కస్తాం స్తోత్రమహేశ్వర విష్ణుశరీరగ్రహణమహమీశానదేవత కాళితాస్తే తోతస్థాం శక్తోతం శక్తిమాన్ భవేదు నాభ్యాది చరణాంతం యసేదు శూలేన పాజిదో దేవి భాజకట్కేన జాంబికే కంఠాసురన్ పాజితావజ్జాని స్వరేణిజ ప్రాచ్యాం రక్ష ప్రదీచ్యాది దండికే రక్ష దక్షిణే బ్రాహ్మణేనాత్మశూలస్య ఉత్తరస్యాం తదేశ్వరి సౌమ్యాని యాని రూపాని త్రైలోకే విచరంతి తే యాని చాత్యంత భోరాని తైరక్షాస్పాం సదాభవం ఖడ్గశూలగదాదీని యాని చాస్త్రాని తేంబికే కర్రవల్లభంగీని తైరస్పాన్ రక్ష సర్వతః కంఠాది నాభ్యంతం యసేదు సర్వస్వరూపే సర్వేషే సర్వశక్తి సమన్వితే భజేభ్యస్త్రాహినో దేవి దుర్గే దేవి నమోస్తుతే ఏతత్తైవ ధనం సౌమ్యం లోచనత్రయభూషితం పాతరః సర్వభూతేభ్యః కాత్యాయని నమోస్తుతే జ్వాలాకరాళమత్యుగ్రమశేషా సుదౌతనం త్రిశూలం పాతరోభీతే భద్రకాళి నమోస్తుతే యనస్తదైత్యతే జాస్వరేణ పూర్యజా జగతు సాఘంటాపాప్తనో దేవి పాపేభ్యో నస్తుతాని వా అసురా శృగ్వదాపంగజజ్జితస్తే కరోజ్వలః శుభాయ కట్కో భవతు చండికే త్వాం నతావయం మూర్ఛాది కంఠాన్యం యసేరు ఖడ్గిని శూడిని ఘోరాగటిని చక్రిణి తదా శంఖిని చాపని బాణభుషుండి పరికాజుత అంగుష్టాభ్యాం నమః శూలేన పాజితో దేవి పాజి ఖడ్గేన జాంబికే ఘంటాసురన పాజి జాపజ్యాని స్వనేన జ తర్జనీభ్యాం నమః ప్రాచ్యాం రక్ష ప్రదీచ్యాం చండికే రక్ష రక్షణే బ్రాహ్మణేనాత్మశూలస్య ఉత్తరస్యాం తదేశ్వరి మధ్యమాభ్యాం నమః సౌమ్యాని యాని రూపాని త్రైలోక్ये విచరంతి తే యాని చాత్యంత ఘోరాని తైరక్షాస్పాం సదాభవం అనాదికాభ్యాం నమః ఖడ్గశూలగదాదీని యాని చాస్త్రాని తేంబికే कनिष्ठिकाभ्यां नमः सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भजेभ्यस्त्राशिरो देवी दुर्गे देवी नमोस्तुते करतलकरपुष्टाभ्यां नमः खड्गिनी शूलिनी घोरा गजनी चक्रिणी तथा शंखिनी चापनी बाणभुषुंडी परिकाजिता हृदयाय नमः शूलेन पाजिरो देवी पाजकट्केन जाम्बिके घंटाश्वरेण पाजि चापत्यानि स्वरेण च शिरसे स्वाहा प्राच्यां रक्ष प्रदीच्यानि दण्डिके रक्ष रक्षणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तदेश्वरी शिखायै वषटो सौम्यानि यानि रूपानि त्रैलोके विचरन्ति ते यानि चात्यन्त घोराणि तैरक्षास्पांस्तथाभवं कवचायुहं खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करवल्लभभङ्गीनि तैरस्पां रक्षतर्वतः नेत्रत्रयाय भूषणो सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भजेभ्यस्त्राजरो देवी दुर्गे देवी नमोस्तुते हस्त्राय भटो भूर्भुवस्सवरोमति दिग्बन्धः खड्गं चक्रगदेषु चापपरिकां शूलं भुषुण्डीं शरः शङ्खं सन्तततीं करैस्तनयनां सर्वाङ्गभूषावृतां नीलास्पद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्सविते हरो कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशोकदेषु कुलिशं पद्मं तनकुण्डिकां दण्डं शक्तिपसिञ्च चर्मजलदं घण्टां सुराभाजनं शूलं पाशसुदर्शने तततीं हस्ते प्रबालप्रभां सेवे सेरिपवर्धिनी महालक्ष्मीं सरोजस्थितां घण्टाशूलहलादिशङ्खवसले चक्रं धनुस्सायकम् चीतांशतुल्य प्रभां गौरी देह सदल माधारभूतां महापूर्वामत्र सरस्वती वनवदे शुम्भादिदैत्यार्दिनीं लम्पृथ्वी तत्त्वात्मिकायै गन्धं प्रकल्पयामि हम् आकाशतत्त्वात्मिकायै पुष्पं प्रकल्पयामि यं वायुस्तत्त्वात्मिकायै धूपं प्रकल्पयामि लं तेजस्तत्त्वात्मिकायै दीपं प्रकल्पयामि वम् अमृततत्त्वात्मिकायै अमृतनिवेदनं प्रकल्पयामि सं सर्वतत्त्वात्मिकायै ताम्बूलादि सकलोपचारपूजां प्रकल्पयामि गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः अस्य श्री चंडी सप्तशती प्रथमचरित्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री महाकाली देवता रक्तदन्तिका बीजं नन्दा शक्तिः अग्निस्तत्त्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे धर्मार्थे जपे विनियोगः खड्गं चक्रगदेषु चापपरिकां शूलं भुषुण्डीं शरः शङ्खं सन्तततीं करैस्तृणयनां सर्वाङ्गभूषावृतां नीलास्पद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तोत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ओं नमश्चण्डिकायै ओं ऐं मार्कण्डेय उवाच सावन्यः सूर्यतनयो यो मनः कच्छतेष्टमः निशामदिदुत्पत्तिं विस्तरात् गततो भव महामायानुभावेन यथा मन्वन्तराधिपः सपभूप महाभागः सावन्यस्तनयो रवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो मना राजा भूत्समस्ते क्षितिमण्डले
प्रजापुत्राणि बोनसान् बभूव शत्रवो भूपा कोला विध्वंसिनस्तदा तस्य तेन वर्त्युत्तमति प्रबलदण्डिनः न्यूनेन प्रसदेर्युद्धे कोला विध्वंसिभिज्जितः ततस्वपरमायातो दददेशाधिपो भवतु आक्रान्तस्य महाभागस्तैस्तदा प्रबलालिभिः कोशोपरं दावोहतं तत्रादिस्वपुरे ततः ततो मृगया व्याधीरवतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रममद्राक्षे द्विजवर्गस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशोभशोभिनो तस्थो किञ्चित्सकालं च मुनिना तेन सत्कृतः एतश्चेतश्च विचरन्तस्पुन्मुनिवराश्रमे सोचिन्तयत्तदा तत्र भवत्वा कुष्ठते सतः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तेन सद्वृत्ते धर्मतः पाल्यतेन वा न जाने सप्रधानो मे शूरहस्ते सदा मतः मम वीर्यवशं यातः कान् भोगान् उपलप्स्यते एवमानिगतानित्यं प्रसादधनभोजनैः अनवृत्यं द्रवन्ते च कुर्वन्यमहीभृताम् असंयग्वयशीलैस्ते कुर्वद्भिः सततं व्ययं सञ्चितस्तोति दुःखेन क्षयं घोषोपमिच्छति एतच्चान्यत्र सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शतः सपृष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः सशोक इव कस्मात्तं दुर्मना इव लक्ष्यते इच्छाकर्णवचस्तस्य भूपते प्रयोजितं प्रत्युवाचतं वैश्य प्रश्रया वरतो नृपं वैश्यपवाच समाधिर्नाम वैश्योः उत्पन्नो घटिनाङ्गुले सोहं भवेत् पुत्राणां कुशला कुशलात्मिका प्रवृत्तं स्वजनानां च ताराणां जात्रं स्थितः किन्तु तेषां गृहे क्षेमक्षेमं किन्तु साम्प्रतं कथं ते किन्न सद्वृत्ता दुर्वृत्ता किन्न मे सुताः राजोवाच ये निरस्तो भवान् लब्धे पुत्रतारादिवर्धनैः तेषु किं भवतश्रेयमनवद्राजमानसो वैश्ववाच एवमेतच्चाप्राह भवानस्पत्कजं वचः किं करोमिमध्राजमवतिष्ठतां मनः येष्यञ्जज्यवचस्ते हन्तरलब्धेन्द्रनाकृतः पतिस्वजनहार्तं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते विगुणेष्वभिबन्धुषु तेषां कृते मे निःश्वासो दौर्बलस्य जजायते करोमि किं यन्न मनस्त्वेष प्रीतिसुधिष्ठितौ मार्कण्डेयमुवाच ततस्थो सहितो विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योतो सतपार्थिवसत्तमः कृत्वा ततो यदान्यायं यदार्हं तेन संविदौ उपविष्टो कदाकाश्चिश्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवं स्वामहं रक्षमिच्छाम्येकं वदस्व ततो दुःखाय जन्मे मनसः स्वचित्ता यत्ततां विना मम त्वङ्गजराज्यस्य राज्याङ्गेष्वति ज्ञानतोपि यदाज्ञस्य गवेतन्मुनिसत्तमा अजञ्जनिकुतपुत्रे तारेर्भृत्यैस्ततोऽग्नितः स्वजनेन्द्र सन्दिग्धतेषहार्थे तथाप्यति एवमेष तदाहं यदावप्यत्यञ्ज दुःख्यतो दृष्टदोषेव विषये ममत्वा कृष्टमानसौ तत्किमेतन्महाभागजन्मोहो ज्ञानिनोरपि ममाश्चित्त भवत्येषा विवेकाण्डस्य मूढता ऋषिर्वाच ज्ञानमस्य समस्यश्च जन्तोर्विषयगोचरे विषयश्च महाभागयान्ति देवं पृथक् पृथक् दिवान्ता प्राणनके चित्रात्रावन्धास्तदापरे केचिद्दिवा तदा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानजो मनसा नत्यं गिण्डितेन हि केवलं यतो हि ज्ञानतः सर्वे पशुपक्षमृगादयः ज्ञानं च तन्मनुष्याणाम् मनुष्याणां च यत्तेषां तुल्यमञ्जत्तथोभयोः ज्ञानैव शतमश्केतान् पतङ्गान् चावदञ्जुषु कणमोक्षात् मोहात् पीड्यमानानपेक्षुता मानुषामनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय तन्वेतान् किन्न पश्यसि तथा भवता वर्ते मोहगर्तेति बाधिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेस्ते यत्तया सम्मोक्ष्यते जगतो ज्ञानिनामविजेतांसि देवी भगवती हिता बलादाकुश्च मोहाय महामाया प्रगच्छति तया विसृज्यते विश्वं जगते चराचरं सैषा प्रसन्ना वरदा ध्रुणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काचिदा देवी महामायेति यां भवान् प्रवीतगतमुत्पन्ना सा कर्माश्चास्ति किन्विजा यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोत्रमिच्छामि तत्तो ब्रह्मविदाम्बरा ऋषिर्वाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समर्पत्यर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्ने च तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकात्मवीकृते आस्तीर्यशेषमवजत्कल्पान्ते भगवान् प्रभुः तदा तावसरो घोरो विख्यातो मधुकैटभो विष्णुकर्णबलोद्भूतौ हन्तं ब्रह्माणमुद्यतौ सदाधिकमले विष्ठो स्थितो ब्रह्मा प्रजापतिः तुष्ट्वा तामसरोजो
सत्तञ्चिदनार्दनौ तुष्टावयोग निद्रान्तामेकाग्रहृदय स्थितः विबोधनार्थाय हरेर्हरिनेत्रकुतालया विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोदतलां तेजत प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वमेव षट्कार स्वरात्मिका स्वधात्मक्षरे नित्येत्रधा मात्रात्मिका स्थिता अर्थमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं वेद जननीवरा त्वयेतद्धार्यते विष्णुं तयेतत्सृज्यते जगतो त्वयेतत्पार्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिश्च धातुष्टिः शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गजनी चक्रिणी तथा शङ्खिनी चापनी बाणभुषुण्डी परिगाजिता सौम्या सौम्यतराधेश सौम्येभ्यस्त्वच सुन्दरी परापराणां परमात्ममेव परमेश्वरी यच्च किञ्चित् क्वचित्तस्य तदद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सात्तङ्गिं स्तूयते मया यया तया जगत्सृष्टा जगत्पात्तित्यजो जगतो सोऽपि निद्रावशं नीतकस्त्वां स्तोत्रमहेश्वरः विष्णुशरीरग्रहणमहमीशानयेव च कालिदास्ते तोतस्त्वां कस्तोतुं शक्यमान् भवेत् सात्त्वमित्तं प्रभावै स्वेदुदारे देव संस्तुता मोहयेतो दुरादर्शावसरो मदकैटवो प्रबोधञ्जनगत्स्वामी नीयता मत्स्यतो लघु बोधश्चक्रीतामस्य हन्तुमेतो महासुरो ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णो प्रबोधनार्थाय रहन्तुं मदकैटवो नेत्रास्य नासिका बाहुहृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थो ब्रह्मणो विक्तजन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकान्नवैः शयिना ततः सतसुजये चतौ मधुवैटवौ दुरात्मानावतिवीर्यपराक्रमौ पंचवर्षसहस्राणि बाहुप्रहरणादिभुः तावत्पलबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरोस्मत्तो प्रीतामिति केशवम् श्रीभगवानुवाच भवेतामद्यमे तुष्टो मम मध्यावभावपि किमन्येन वदेनातयेतावद्धिवृतम् मम ऋषिर्वाच पञ्चिताभ्यामिति तदा सर्वमापोमयम् जगतो विलोक्यताभ्यां गतितो भगवान् कमलेक्षणः आवाञ्जहिन यत्रोर्वीसरिरेण बलिप्रदा ऋषिर्वाच तदेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वेच्छन्ने जगने सरसीतयो एवमेषा तमुत्पन्ना ब्रह्मणा समस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयश्रृणुमदामि ते ऐं वो जय जय श्रीमार्कण्डेय पुराणे सावण्डिके मन्वन्तरे देवी माहात्म्ये प्रथमः जगदम्बार्पणमस्तु अस्य श्री सप्तशती मध्यमचरित्रस्य विष्णु ऋषिः उष्टिच्छन्दः श्रीमहालक्ष्मीर्देवता दुर्गा बीजं शाकम्भरी शक्तिः वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थे जपे विनियोगः ध्यानम् अक्षस्तः परशुगदेषु कलशं पद्मं धनकुण्डिकां दण्डं शक्तिमसिञ्च जन्म जलदं घण्टां सुधाभाजनं शूलं पाश सुदर्शने च ददतीं हस्ते प्रवालप्रभां सेवे सेरिपवर्तिनीं महालक्ष्मीं सरोजस्थिताम् ॐ नमश्चण्डिकायै ॐ ह्रीं ऋषिरुवाच पुरा शुम्भरुशुम्भाभ्याम् देवासर्वभूर्युक्तं पूर्णमप्तशतम्बुरा महीषे सदा नामतिपेतेमानाञ्च पुरन्दरे तत्रासुरैर्महावीरैर्देवसैन्यं पराजितौ जित्वा शतकरा देवानिन्दो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्तयत्रेषु गरुडध्वजौ यथा वर्तन्तजोस्तत्तन्महिषासुरदेश्यतौ चतुषाः कथयामासु दैवाभिमविस्तरौ सूर्येन्द्राकल्नेन्दूनायमस्य वरुणस्य च अन्येषां चाधिकाराः सस्वजमेवाधितिष्ठति स्वर्गानिराकृताः सर्वे तेन देवगणाभवि वितरन्ति यथा मत्यामहिषे रुद्रात्मना एतत्त्वकटतं सर्वमवरादिविचेष्टतं शरणं च प्रसन्ना स्तोमतश्च विचिञ्जता यत्थं निशम्य देवानां वचासि मधुसूदनः चकारकोपं शम्भुश्च भुगुडी कुटिलाननौ ततोऽधिकोपपूर्णस्य दिक्यनोमदनात्ततः निश्चक्रामहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनं निर्गतं समहत्ते कतच्चैकं समगच्छत ददृशस्ते सुरास्तत्सत्पालाव्याप्तजगन्तरम् अतलं तत्र दत्तेज सर्वदेव शरीरजम् एकस्तन्तनभूर्णादीव्याप्तलोकत्रयन् दिशा यतभूच्छां भवन्तेजस्तेनाजायत तन्मुखौ यां येन च भवन् केशा बाहवो विष्टतेजसा सौम्येन स्तरयोर्मध्यमैन्द्रेण च भवतु वारुणेन च तङ्घोरुडतम्बस्तेजसा भवः ब्रह्मणस्तेजतापादो तदङ्गुल्योर्कतेजसा पशूनाञ्जकरान्गुल्यक्कोपेडे रचनासिका तस्याश्च दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रयन्तज्ञे तथा
पावकतेजसा ब्रवोच संजयोस्तेज श्रवणावनिलस्य अन्येषां चैव देवानां सम्भवस्तेजसां शिव ततः समस्तदेवानां तेजो राजतमत्तवा तां विलोक्यपदं प्रापरपरामहिषाद्यताः शूलं शूलादिनिष्कष्टततो तस्केऽपिनाकदृगो समट्पाट्य स्वचक्रदः शङ्खञ्जवरणं शक्तिं ततोदस्के हुताशनः भारतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रविन्दस्य वट्पाच कुशलातपराधिपः ततो दच्छेदहस्राक्षो घण्टामैरावदाद्गजाद् कालदण्डाच्च बोदण्डं पाशं जाम्बवदत्तदौ प्रजापतिश्चाक्षमालां ततो ब्रह्माकमण्डलं समस्तरोमभूपेशरिदश्पेद्दिवाकरः कालस्य दत्तवान् खड्गं तस्के जन्मजनन्मलं क्षीरोदश्चामलं भारमजरे तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कनकादिजा अर्थचन्द्रं तथा दिव्यं केयूरां सर्वबाहुलो नोपरो विमलो तद्दग्रे एकमनुत्तमम् अङ्गुलीयकरत्तानि समस्ता स्वङ्गुलीषुजा विश्वकर्मा ततोदस्के परशुं जाजनन्मलं हस्तान्यनेकरूपाणि तदाभ्येद्यं च दंशनम् अम्लादपङ्कजामालां शिरस्य रजजापरा अतदज्जलधस्तस्के पङ्कजं चातिशोभनम् हिमवान्वाहनं सिंहं दत्तानि विदारिजा तथा वशून्यमसुरया पारपात्रं धनाधिपः शेषश्च पर्वनागेशो महामनविभूषितं नागहारं ततोदस्के दत्तेज पृथिवीविमा अन्येरपसरे देवी भूषणे राजदेस्तदा सम्मानितान नादोट्टे सातः सर्मुहुर्मुहुः तस्यानाथेन घोरेण कुच्छ्रा भूरितन्नभः प्रतिशब्दो महानुभूतो शिक्षवः सकलालोकाः समुद्रास्य गम्भीरे जटालवदलादेल सकलास्तमहीधराः जये च देवास्य बुधातामोजः सिंहवाहिनीं तुष्टवर्मणयश्चैम्नां भक्तं नाप्तमूर्तयः तुष्टासमद्धं तं दग्धं त्रैलोक्यमवनारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्थिरताजिताः आख्यमेति दुक्रोधादाभाश्चमहितादरः अभ्यतावचतं सप्तमशेषेण शरीर्वतः सददर्श ततो देवीं ज्ञाप्तलोकत्रयां दिशा पादाक्राञ्जानतमों किरीटो लिखिताम्बरां क्षोभितासे च पातालां धनुज्जान स्वरेण दिशो वचतहस्तेन समन्ताद्याप्यतं स्थितां ततः प्रवृते युद्धं तया देव्या सरस्वतां शस्त्रास्त्रैर्बहुधा मुक्तेनादीव जगन्तरो महिषादरतेनानीश्चिक्षराक्षो महादरः ययते चामरश्चान्येश्च तरङ्गबलान्वितः तथा नामैर्यजद्विरगृणाक्षो महादरः अजित्यताजिदानाञ्जतहस्रेण महाहनुः पञ्चाशद्भिस्सलो महासरः भास्कलो जीधैरणे गजवाजतहस्रो घेरणे के परिवारतः वृतो रथानां कौट्यात् युद्धे तस्मिन्न युध्यता विडालाक्षो युधानां च पञ्चाशद्भिरथायुधैः शिशिते संयुगे तत्रथानां परिवारितः अन्ये च तत्र यतशो रथनागायैर्वृताः शिशिते संयुगे देव्या सह तत्र महासुराः कोटिकोशलहस्रेण तथानां दण्डिनान्तरा हजानां च मृतो युद्धे तत्रागो महिषासुरः तोपरे पिण्डपाले त्यक्तवेन मुसलैस्तथा शिशिते संयुगे देव्या खड्गे परशभट्टिजैः केचित् पाशांस्तदावरे देवीं खड्गप्रहारे चिदेतां हन्तं प्रतिक्रमो सापि देवी चतस्त्राणि चण्डिका लीलयैव प्रचिच्छे जनस्त्रास्तवर्षिणी हराजस्तानना देवी स्तूयमाना सुरशिभिः ममोजागरदेहे चतस्त्राण्यस्त्राणिजेश्वरी सोमकृतो तथतो देव्या वाहनकेतरी चचारासरसैन्ये जपनेष्वभवताशनः निःश्वासा मम तेजांश्च युध्यमाना रणेम्बिका तदेव सत्यः सम्भूता गणा शतसहस्रतः युजितस्ते वर्षभिर्भिन्दिपालाशिपट्टि नाशयन्तो सर्वगणां देवी शक्तिपब्रह्मिताः अवारयन्त मनहान् गणाशङ्कांस्तदावरे मृदङ्गाश्च तदैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गतया शक्तिवृष्टिभिः खड्गादिभिश्चितरोदितकानमहासुरान् पातयामास दैवान्यान् घण्टास्वरविमोहितान् असुरान्धविभाषेण मध्वाचान्यानकर्षयतु केचित् कुधापदास्तीक्ष्णे खड्गमातैस्तदावरे विपोदितानि मातेन गतया भविषेदते फेमश्चक्रे च ध्वजलमुशलेन प्रशम्भताः केचन निपतिता भूमो भिन्ना शूलेन वक्षरे निरन्तराशरोगेण कृतागे चित्रराजिरे शेनानुकारण प्राणामृतश्चरितात्तराः केशाञ्चित्पाहवश्चिन्नाश्चिन्नग्रीवास्तदावरे शिरासुपेजरन्येषामन्ये मध्ये वितारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरव्या महासुराः एकवाक्पक्षचरणात् केचिद्देव्याद्विधाकृताः छिन्ने विचान्ये शिरसपतिता पुनरुत्थिताः कबन्धायुर्देव्या गृहीतपरमायुधाः नरदस्यात्सरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्न शरदः खड्गदिक्तिष्ठमानयः पातिरेण तदागाश्वेन सरेश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शौडितोगामहानद्यस्तद्यस्तस्य प्रचुश्रुवः मध्ये जातरसैन्यस्य वारणासुरवाजिना क्षरेण तन्महासैन्यवसुराणां तथाम्बिका निन्येक्षजं यथावन्यस्तुलजारमहादयौ सतसिंहो महाराजमुत्सृतं धृतकेसरः शरीरेभ्यो परारीणामसूर्यव विजन्मति देव्या गणेस्तदैस्तच्च कृतं युद्धं तथा सरेः यथैषां तुष्टवृते वा पुष्पपुष्टिर्मजो दिवि जय जय श्रीमार्कण्ड
మార్కండేయ పురాणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वितीयः जगदम्बार्पणमस्तु। ओम नमश्चण्डिकायै। ओम ऋषिर्वाच निहन्यमानन्दत्सैन्यमौलोक्य महासुरः सेनानीश्चिक्षरः कोपाजियो योद्धुमथाम्बिकां तदेवीं शरवर्षेण सुवर्षमरेजुरः यथा मेरुगिरे शृङ्गन्तोयवर्षेण तो यदः तस्य छत्वातो देवी लेलेव शरोत्करान् जगानतुरगान् बाणैर्गन्तारं चैव वाजनाम् इच्छेद च धनस्सद्योध्वजं जाति समत्सृतं विव्याधजैव गात्रैर्छिन्नधन्वानमाशकैः सच्छिन्नधन्वा कृतोहदाश्वातसारदैः अभ्युधावदां देवीं खड्गजर्मधरोदुरः सिंहमाहत्य खड्गेन दीक्षणधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गोपजं प्राप्य बभालं नृपनन्दन तदा जग्राशूलं सकोपाधरणलोचनः चिक्षेपचतस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरभिबिम्बमिवाम्बरात् दृष्ट्वा तदापदच्छोलं देवी सोलममुञ्जदा तेन जत्सतदानेतं सोलं स च महासुरः हदे तस्मिन् महावीर्य महिषस्य च मोपदौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोपशक्तिं मोचादेव्यास्तामम्बिकाधृतम् ओङ्काराभेदां भूमोपादयामास निःप्रभां भग्नां शक्तिन्निपतिदां दृष्ट्वा क्रोधसमन्वितः इक्षेपजामरशोलं बाणैस्तदपि साच्छनत् ततः सिंहस्समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधेदेनोच्चे स्त्रिदशारिणा युध्यमानो तस्तस्तु तस्मान् नागान् महीङ्गतो युधादेव संरब्धौ प्रहारैरतिदारुणैः ततो वेगार्थमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रस्य देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापादैः सूर्णयामासजोद्धरम् बाष्कलं भिन्निपालेन बाणैस्ताम्रं ददान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुम् त्रिनेत्राजित्रिशूलेन जगान परमेश्वरी बिडालस्याजनाकायात् पातयामास वैशिरः दुर्धरन्दर्मकञ्चो भौशरेन्निन्येयमक्षयम् एवं सङ्घ्रीयमाणे दुःसुसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तण्डप्रहारेण कुरुक्षेपैस्तदापरान् लाङ्गूलदारितांश्चान्यान् शृङ्गाभ्याञ्च विदारितान् वेगेन कांस्तपरान्नादेन भ्रमणेन च निःश्वासभवनेनान्यान् पातयामास भूतले निपात्य प्रमदानेकमभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपञ्चक्रेततोऽम्बिका सोऽपि गोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां मर्वदानिच्चान् जिक्षेपजननादज एकभ्रमणविक्षुन्नामहीतस्य व्यशीर्गिता लाङ्गूलेन तस्याभ्यप्लावयामास सर्वतः द्रुतशृङ्गविभिन्नाश्च खण्डं खण्डं युर्धनाः तासानिलास्ताश्चतुसो निपेतर्नभसोजलाः इति क्रोधमाद्धातमापदन्तं महासुरं दृष्ट्वा सा चण्डिकापापं तद्वदाय तदाकरोत् साक्षिप्तादस्य वैपाढ्यं तम्बबन्धमहासुरं तत्याजमायतन्रूपं सौबद्ध्वा महामृधे नरसिंहो भवत्सद्वयावत्तस्याम्बिकाजरः क्षणत्तदावत्पुरुषः खड्गपाणिरदृश्यत तत एवाजपुरुषं देवी छेदसायकैः खड्गचर्मणासाभ्यं ततस्वभून्महागजः करेण च महासिंहन्तं च कर्षजगर्जज कर्षदश्च करं देवी खड्गेन निराकृन्दत माहिजं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका बाणमुत्तमम् अभो पुनः पुनश्चैव जहासा ऋणलोचना नरसोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च जिक्षेपचण्डिकां प्रतिभूधरान् सचतान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तन्मदोद्धोतमुखरागाकुलाक्षरं देव्युवाच गर्ज गर्जक्षणं मूढमधु यावत् पिबाम्यहं मया त्वयः ते त्रयो गर्जिष्यन् यासुदेवताः ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडगित् ततः सोपदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् दिव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासना देव्या शिरश्छेत्त्वा निपातितः ततो हा हा कृतं सर्वं दैत्यसैन्यन्ननाशतत् बृहर्रञ्जपरञ्जग्मुस्सकला देवतागणाः तुष्टुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपदयो नन्दरदस्याप्सरोगणाः। जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये तृतीया जगदम्बार्पणमस्तु। ओं नमश्चण्डिकायै। ऋषिरुवाच विक्रालयस्वरगणान् हेतेति वीर्ये तस्मिन् दुरात्मने दुरारिबले च देव्या तान् दृष्ट्वा प्रणतिनं रशिरोधरां सा वाग्भप्रहर्षफलकोद्गमचारुदेहाः देव्या जया तत्तद्वञ्जगदात्मशक्त्या निःशेषदेवि गणशक्तिसमोहमूर्त्या तामम्बिकामखिलदेव महर्षिपूज्यां भक्त्या नदास्म विदधातु शुभानिशानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्माहरस्य नयवक्तमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशोभैः स्मतिं करोतु या श्री स्वयं सुकृतिनां भवनेश्व लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सदाङ्कुलजनप्रभवस्य लज्जातान्तां नदास्म परिपालय देवि विश्वं किं वर्णयाम तपरोपमचिञ्चमेतत् किञ्चातिवीर्यमसुरक्षजगारि भूरि किञ्चाहवेषु दुरितानि तवाद्भुतानि सर्वेषु देव्य सुरदेवगणादिकेषु एतत्समस्तजगदान्तरिगणाविदोषैर्न ज्ञायसे हरिहरादिभिरप्यवारा सर्वात्रयाखिलमिदं जगदं सभूतमव्याकृताय परमावकृतिस्तमात्या
समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा सवे पितृगणस्य च तृप्ते दृत्यार्घसे त्वमत एव जनेष्वधा च या मुक्तेः द्रवचिन्त्य महाव्रतात्मोऽभ्यस्यसे सुनगितेन्द्रगतधारैः मोक्षार्थिभिर्मनिभिरस्तमस्तदोषैर्विद्याजा भगवती परमाहि देवी शब्दात्मिका सुमलर्ग्यशान्निधानमुद्गीधर्म्य साम्नां देवीत्रये भगवते भवभावनाय वार्ता सर्वजगदां परमार्थिहन्त्री मेधासि देवी दाखिलशास्त्रधारा दुर्गा च दुर्गभवसागरनवरसङ्गा त्रीकैटभार्य हृदयकृता दिवासा गौरी त्वमेव शिशुमौलिकृतप्रतिष्ठा ईषत्साहसमलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्युद्भुतं प्रहृतमात्रशादधापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी गुप्तं प्रकटीकरालमुद्यच्छाङ्कसदृशच्छवियन्न सत्यः प्राणान् मुमोच महिषस्तदते विचित्रं कैर्जीविते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवते भवाय सत्या विनाशकतुगोपपदे कुलानि विज्ञातमेतद्धुनैव यतस्तमेतन्नेतं बलं सुविबलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यच्छांसि न च सेदति धर्मवर् येषां सदा भृदयदा भवते प्रसन्ना धर्म्याणि देव सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृते करोति स्वर्गं प्रयाति च ततो भवते प्रसादान् लोकत्रये फलदानुदेवितेन दुर्गे स्मृता हर्षभीतमसेर्जन्तो स्वस्थे स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिकात्मधन्या सर्वोपकारकरणाय दयार्द्रिता येभिर्हतैर्जगदुपैतु सुखं तदैते कुर्वन्त नाम नरकायच्छनाय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तमत्वेति नो नम हितान् विनिहंसि देवी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरा नरिषयत्रहिणोरिशस्त्रं लोकान् प्रियां इत्थम् अतिर्भवति देष्वभिदेति साध्ये स्फुरणैस्तुधोग्रैः शूलाग्रकान्तिनिभेन दृशोऽसुराणां यन्नागता विलयमं सुमदिन्दुखण्डयोग्यानन्दविलोकिदान्तदेतत् दुर्वृत्तवृत्तशमान्तवदेविशीलं रूपं तथैतदभिचिन्त्यमतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेव पराक्रमाणां वैरिष्यो प्रकृतेव दयात्तयेत्थं केनोपमा भवदेस्य पराक्रमस्य रूपं चरित्रभयहार्यदहारिकुत्र चित्ते कृपा समरनिष्ठता च दृष्टात्तयेदे वरदे भुवनत्रयेऽपि त्रैलोक्यमे दखिलं रिपुनाशनेन त्रादन्त्वया समरमोद्धरदेपि हत्ता नीतादिपं रिपुगणा भयमप्यवास्तमस्माकमन्मदशरारि भवन्नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन जाम्बिके घण्टास्तुनेन न पाहि चापज्यानिस्तुनेन जा प्राच्यां रक्षप्रदेच्यां च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां दधीश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि यात्यन्तघोराणि ते रक्षास्मां सदा भवं खड्गशोलकदादीनि यानि यास्त्राणि तेऽम्बिके करपल्लवसङ्गेन तैरत्मान् रक्षसर्वतः ऋषिरुवाच एवं सुधासुरे दिव्ये कुसुमे नन्दनोद्भवैः अर्चिताजगदान्धा त्रितथा गन्धानुलेपनैः भक्त्या नमस्ते श्रीधेर्दिव्यैर्धूपैः सुपूजिता राह प्रसादसमुखे समस्तान् प्रणदान्धुरान् देव्युवाच म्रियतान्त्रिधः सर्वैदस्मत्तभिवाञ्छितं देवाऊजुः सर्वन्न किञ्चिदवशिष्यते यदयन्न हतश्चित्ररस्माकं महिषासुरः यदि चापि विरोधे यस्तयात्माकं महेश्वरी संस्मृतात्मनो हिंसेधः परमापदः यस्य मर्त्यस्तवैरेभिस्तां स्तोष्यत्यमलानने कौबेर्मधयाम्यञ्च चक्राते वरुणस्किता तावयोपनर्धिञ्च चक्रधर्वह्यकर्म च ततो देवाभिनर्धोता भ्रष्टराज्याप्राजिताः कृताधिकाराः सिद्धिदास्ताभ्यां सर्वे निराकृताः महासराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं रोदत्वयधा पुच्छस्मृताघिराः भवतान्नाशयिष्यां नित्क्षणात् परमापदः इति कृत्वा वदन्देवा हिमवन्तन्नगेश्वरं जग्मुस्तत्र तदेवीं विष्णुमायां प्रदष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सतन्नमः नमः प्रकृत्यै भद्रायै निगिता प्रणदात्मदां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्सनायै चेन्दुरूपिण्यै सुखायै सततन्नमः कल्याण्यै प्रणदां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूवृतां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततन्नमः अतिसौम्यातिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति क्षिप्तिदा नमस्तस्यै नमः या देवी सर्वभूतेषु विष्णुमायेति क्षिप्तिदा नमस्तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति क्षिप्तिदा नमस्तस्यै नमो नमः या देवी यभिधीयते नमस्तस्यै नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमः
या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमः छायारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः तृष्णारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता शान्तिरूपेण श्रद्धारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै नमो नमः नमस्तस्यै नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु नमस्तस्यै नमो या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता अखिलेषु या भूतेषु अखिलेषु या भूतेषु सन्दस्यै व्याप्तिदेव्यै नमो नमः चित्रूपेण याकृत्समेत व्याप्यस्थिता जगत् नमस्तस्यै नमः चित्रूपेण याकृत्समेत व्याप्यस्थिता जगत् नमस्तस्यै नमः चित्रूपेण याकृत्समेत व्याप्यस्थिता जगत् नमस्तस्यै नमो नमः तदाश्रये पूर्ववेक्षया तदा सुरेन्द्रेण दिनेषु देवता करोतु सा न शुभैतरीश्वरी शुभानिपत्राण्यभिहन्तु जापदः यासां प्रतञ्चोद्धतदैत्यदापतेरस्माभिरीषा च सुरेर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातमभ्यायोतो ये जाह्नव्यान् नृपनन्दनां सा प्रवीत्तां सुरां शुभ्रोर्भवद्भिस्तु वितेत्रका श्रीर्घोरदश्चास्या समुद्भूता प्रवीच्छिवा स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गितायान्तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां समनोहरं भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय जाख्याता देव समनोहरा ताप्यास्ते श्रीमहाराजा भासयन्ती हिमाचलं नैव तादृक्पजद्रोपं दृष्टं केनचिदुत्तमं ज्ञायिताङ्गाप्यसा देवी गृह्यताञ्जासुरेश्वरा श्रीरत्नमतियार्वङ्गी द्योतयन्ती धृत्विजा साधुतिष्ठदेत्येन्द्रतां भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजास्वादीनि वै प्रभो त्रैलोक्येत समस्तानि साम्प्रतं भान्ति गजरत्नं पुरन्दरात् पारिजातश्चायं तथैवोच्चैश्रवाहयः
विमानं हं संयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानि तिङ्गदासीत् वेदसोद्भुतं निधिरेश महाबुद्धः समानीतो धनेश्वरात् किञ्जल्किनीन्द्रदौजाब्धिर्माला मम्लानपङ्कजां छत्रं देवारुणङ्गे हे काञ्चनस्रावतिष्ठति तथा यंस्यन्दनवरो यः पुरासीत् प्रजापते मृत्योत्क्रान्तिदानामशक्तिरीषत्वया हृता काशिस्थलराज्यस्याभातस्तव परिगृहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः गह्नेश्चापि दौतुभ्यमग्निशोचे च वाससि एवं दैत्येन रत्नान् समस्तान्याहृतानदे श्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येत वजशुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दोतं देव्या महासुरः इति चेत् च भक्तव्यासागत्ता वचनान् मम यथा चाभ्येत सम्प्रीत्या तथा कार्यं त्वया लघु च तत्र गत्ता यत्रास्ते शैलोद्येतेतुरोभने ताञ्च देवीं तदप्राहस्रक्ष्णं मधुरया गिरा दूत उवाच देवी दैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूत अम्बरीर्दस्तेन तत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यस्सदा देवयोनिषु निर्दिदाखिल दैत्यारिस्य यदानुत्वदत् मम त्रैलोक्यमखिलं मम देवावशानुगाः अनुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नामं वस्यान्यशीर्तः तथैव गजरत्नं चाहृतं देवेन्द्रवाहनं क्षीरोदमदनोद्भूतमस्य रत्नं ममामरीः उच्चैश्रवसंज्ञं प्रणवत्य समर्पितं यानि जान्यानि देवेषु गन्धर्वेषु होरगेषु च भूरत्नानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतान् तान् देवी लोके मन्यामहे वयं सात्तमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वा पुनिशुम्भमुरुविक्रमं भजत्तञ्जलापाङ्गिरत्नभूता शिवय्यतः परमेश्वर्यमतलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्यातमालोच्य मत्परिग्रहतां व्रजा ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरां तस्मिता जगो दुर्गा भगवते भद्राये दन्धार्किते जगत् देव्युवाच सत्यमुक्तं दयानात्र मिथ्या किञ्चित् प्रयोजितं त्रैलोक्यादिशुम्भोनिशुम्भश्चापितादृजः किन्द्वत्रैप्रतिज्ञातं मिथ्या तत्कृते कथं श्रूयतामल्पबुद्धित्तात् प्रतिज्ञाया कृता परा यो मां जगति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिफलो लोके समे भर्ता भविष्यति तदा गच्छतु रम्भोऽत्रनिशुम्भो वा महासुरः माञ्जित्ता किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्ता च मैवं दन्देवि ब्रूहि ममाकृतः त्रैलोक्येकः पुमामसुष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधे तिष्ठन्ति सम्मुखे देवी कुम्भनस्त्री त्वमेकिका इन्द्राद्याः सकला देवास्तत्सर्येषान्न संयुगे शुम्भादीनाङ्गदन्देषां श्रीप्रियास्य सम्मुखं सात्वं गच्छमयेवोक्ता वार्षं शुम्भनिशुम्भयोः केशाकर्षणनिर्धुतगौरवामागमिष्यसि देव्युवाच एवमेतत्फले शुम्भोनिशुम्भश्चातिवीर्यवान् किङ्करप्रतिज्ञामेदनालोचितावुरा सत्त्वं गच्छमयोक्तं वेदेतत् सर्वमादृतः तदा चक्षुषुरेन्द्रायसयुक्तं करोतु ददु सावर्णिके मन्त्रे देवीमाहात्म्ये पञ्चमः जगदम्बार्पणमस्तु ॐ नमश्चिण्डिकायै ऋषिरुवाच देव्यास्तदूतमर्षपूरितः समाजष्टसमागम्य दैत्यराजाजिविस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्या सुरराट्ततः सक्रोधप्राह दैत्यानामधिबन्धूम्रलोचनं हे धूम्रलोचनाहृत्वं सुसैन्यपरिवारितः तामानैव लाद्दुष्टाङ्गेशा गृहणविक्फलां तत्परित्राणदः कश्चिदिवोत्तिष्ठते परः अहं दव्यामरो वा वीक्षकं धर्म एव वा ऋषिरुवाच तेनाज्ञप्तस्तदशीघ्रं सदैत्यो धूम्रलोचनः व्रतषष्ट्यासहस्राणां सुराणां धृतञ्जयौ सदृष्ट्वा तां ददो देवीन्दुहिनाजलसंस्थितां जगादोच्चैः प्रियाहितमूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवते मद्भर्तारमुपैष्यते ततो बलान्नयाम्येषकेशा कृष्णविक्फलां देव्युवाच दैत्येश्वरेण प्रहित बलवान् बलसंवृतः बलान्नैष मामेवं ततः किन्ते करोम्यहं ऋषिरुवाच इत्युक्तस्वभ्यधावतामसुरो धूम्रलोचनः हुङ्कारेणैव दम्भत्मसाच्चकाराम्बिका ततः अध क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षदा जगैश्चेक्ष्णैस्तदा शक्तिपरस्वधेः ततो धुत्सटकोपात् कृत्वानादं सुभैरवम् अपादासुरसेनायां सिंहदेव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्याचाधरेणान्यान् जघान सममहासुरान् नखैः कोष्ठानकेसरी तथा दलप्रहारेण असुरान् च कृतवान् पृथक् विच्छिन्नपादरसः कृतास्तेन तथापरे पपोचरुधरङ्गोष्ठादन्येषां धृतकेसरः क्षणेन तत्फलं सर्वं क्षयन्नेतं महात्मना तेन केसरिणा देव्यावाहनेनातिकोपिना श्रुत्वा तमसुरं देव्यानेहतं धूम्रलोचनं बलं चक्षेतं कृत्सन्देवी केसरिणा तवा युगोपदित्याधिपतिशुम्भप्रस्फुरिताधरः आज्ञापयामास चण्डमण्डौ महासुरौ हे चण्ड हे मण्डबलैर्बहुविप्रवारितौ तत्र गच्छत गत्ता सासमानिजितान् लघु केशेष्वाकृष्य बद्धा वायुधवः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हदायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्धा गृहीत्वा धामधाम्बिकां जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये षष्ठः जगदम्बार्पणमस्तु
ఓం నమశ్చండికాయై ఋషిరువాచ చన్నమండపురోగమా ఏజింగులోపేతాయిరభ్యుద్యదాయుధా దదృశస్తే తతో దేవీ మేడద్ధాసాం వ్యవస్థితా సింహస్యోపరి శైలేంద్రశృంగే మహతి కాంచనే తే దృష్ట్వా తాం సమాదాతమత్తిమం చక్రరుత్యతా ఆకృష్టజాపాశధరాస్తధాన్యే తత్సమీపగా తతః కోపంచకారోच्चैरम्बिका तानरेन् प्रति कोपे अनुजास्यावदनं मधेवरन्नमभूत्तदा भ्रुकुटीकुटिलात्तस्यालाडफलकादृतं कालीकरालवदना विनिष्क्रां दासिपाशिनी विचित्रघट्टाङ्गधरान्नरमाला विभूषणा दीपचर्मपरिधाना दुष्कमां सातिभैरव अतिविस्तारवदना जिह्वाललनभीषणा निमग्नारक्तनेनादा पूरितदिङ्मुख सावेगेनाभिपतिता घातयन्ती महासुरान् सैन्यतत्र सुरारे नाम भक्षयतत्बलं पार्ष्णिग्राहाङ्ग्रग्राहयोधघण्टा समन्वितान् समादायिकहस्तेन मुखे क्षेपवारणान् तथैव योधं त्वरगेरथं सारथिनाथः निक्षिप्य वक्रे दशनैश्चर्वयन्ति भैरवम् एकं जग्राह केजग्रीवायामधचापरं पादेनाक्रम्य दैवान्यमृषान्यमबोधयत् तैर्मुक्तानि सहस्राणि महास्त्राणि तथासुरैः मुखे जग्राहर्षा दशनैर्मथितान्यपि बलिनान्तत्बलं सर्वं शराणावरात्मनां ममर्दाभक्षयञ्चान्यान्याश्चात्ताडयत्तदा अशिरानेहताः केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरादन्ताग्राभे हतास्तथा क्षणेन तत्बलं सर्वं शराणान्निपातितं दृष्ट्वा चन्द्रभिरुद्रावताङ्गालीमितभीषणां भीमाक्षेन्तां महासुरः छादयामाश्चक्रैः समुण्डाः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानन्दन्मुखं बभुर्यथार्कविमानसुभोनिघ्नोदरं ततो जहासा दृशा भीमं भैरवनादिनी कालीकरालवक्त्रान्तरदुर्दर्शधनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावता गृहीत्ताजास्य केरे शिरस्तेनाजनाच्छनद् अधमुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डन्निपातितं तमप्यवादयद्भौमो सा खड्गाभिहतं मृषा हतशैरं तदस्यैन्यं दृष्ट्वा चण्डन्निपातितं मुण्डं च सुमहावीर्येन्द्रियो भेजे भयातुरं शिरश्चण्डस्य काली चागृहीत्ता मुण्डमेव च प्राह प्रचण्डाट्टाजविश्रमभ्येति चण्डिकां मया तमात्रो बहुतो चण्डमुण्डो महापटु युद्धयज्ञे स्वयं शुम्भनिशुम्भं च निष्कसि ऋषिरुवाच तावानितो तो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणे ललितं चण्डिकावचः यस्माच्छण्डं च मुण्डं च गृहीत्ता तमुपागता चामुण्डेते ततो लोके ख्याता देवी भविष्यसि। ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनन्त्रे देवी माहात्म्ये सप्तमः जगदम्बार्पणमस्तु। ओम नमश्चण्डिकायै ऋषिरुवाच चण्डेजनहते दैत्ये मुण्डे च विनिपातिते बहुलेषु सैन्येषु क्षगिते सुश्रेश्वरः ततः कोपराधेन चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिर्दायुधाः कम्बोनाञ्चितरशीतिर्नित्यान्तु सबलैर्वृताः कोटिवीर्याणि पञ्चाशराणाङ्कुलानि वै यदङ्कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हदामौर्याः कालकेयास्तासुराः युद्धाय सज्जा निर्यान्तु आज्ञात्तरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः आयान्तञ्चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जासनैः पूरयामास धरणे गगनान्तरं ततसिंहो महानादमतीव कृतवान् नृप घण्टासनेन तन्नादाम्बिकाजोपब्रह्मयित् धनुर्जासिंह घण्टानान्नादा पूरितदिङ्मुखाः निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्ये चतुर्दिशं देवी सिंहस्तथा काले सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विजां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेशगुः विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यः विनिष्क्रम्य तद्रूपैः चण्डिकाञ्जयोः यस्य देवस्य द्रूपं यथा भूषणवाहनं तद्वदेव दच्चक्रसरान् योद्धमायुः साक्षादुत्तरकमण्डलुः आयाता ब्रह्मणशक्तिर्ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महायवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारीयुक्तहस्ता चामयोरवरवाहना योद्धमभ्यायो दैत्यारम्बिका बहुरूपिणी तथैव वैष्णवीशक्तिर्गरुडोपरिसंस्थिता शङ्खचक्रगदाचार्यखड्गहस्ताभ्यपाययो यज्ञवाराहमतलं रूपं या बिभ्रतो हरेः शक्तिस्साप्यायो तत्र वाराही बिभ्रतीधनं नारसिंहेन्द्रसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षय वक्षप्तनक्षत्रसंहतिः वज्रहस्तादेवेन्द्रिय गजराजोपरिस्थिता प्राप्ता सहस्रनेना यथा चक्रस्तथैवदा ततः परिवृतास्ताभिरीशानो देवशक्तिभिः हन्यन्तां शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात् विनिष्क्रां तातिभीषणा चण्डिकाशक्तिरत्युग्रा शिवा शतनिनादिनी ईशानमपराजिता दूतत्तङ्गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन्निशुम्भं च दानवापतिगर्वितो येषान्ये दानवास्तत्र युद्धाय त्रैलोक्यमिन्द्रलभतां देवाः सन्तः विर्भुजः यूयं प्रयातपातालङ्यति ये विदुमिच्छत बलावले पाददच्छेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छदुर्प्यन्दमच्छवा पीडितेन वः यतो नियुक्तो दौत्येन दया देव्या शिवस्वयं शिवदूते लोकेऽस्मिंस्ततः साख्यातिमागता देवधृत्तावजो देव्या सर्वाख्यातं महासुराः
अमरशापुरदाजग्मर यत्र कात्यायने स्थिता ततः प्रथममेवाग्रे शरशक्तिरुष्टिवृष्टिभिः नामरशास्तान् देवी अमरारय सा च तान् प्रहितान् बाणान् छोलशक्तिपरश्वधान् इच्छेदलीलयाद्धमादा धन्वर्मुक्तैर्महेषुभिः तस्याकृतस्तथा काले सोलपातविदारितान् खट्वाङ्गपूजिताश्चार्यन् कुर्वती व्यचरस्तदा कमण्डलविधिराक्षेपहतवीर्यान् हतोजसा ब्रह्माणी जागरोच्छत्रुन् येन येन स्मधावति नहे चरित्रशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमारी तथा शक्त्यादिकोपना शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरोगप्रवर्षिणः तण्डप्रहारविद्युत्तादमुट्राग्रक्षतवक्षता वाराहमूर्त्यान्यपदं चक्रेण च विदारिताः नगैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारदमे च चाराजो नादा पूर्णदिगम्बर चण्डाट्टहादैरसना शब्दोत्यभिधूरिताः पेतुपृथिव्यां प्रतिदास्तांश्चकादातसातदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् नित्याभ्यवाजैर्विविधैर्नैषृते वारसैनिकाः पलायनपरान् दृष्टा दैत्यान् मातृगणार्थितान् योद्धुमभ्यायो क्रुद्धः रक्तबीजो महासुरः रक्तबिन्दृगदा भूमो पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् प्रमाणो महासुरः युधे सकदा पाणिरन्ध्रशक्त्या महासुरः ततश्चेन्द्रियस्य वज्रेण रक्तबीजमताडयितु कुलिशेना तस्यासु बहुदुश्रावशोणितं समुत्तस्तुस्ततो योधः शत्रूपाः सत्पराक्रमाः यावन्तः पतितास्तस्या शरीराद् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चाविविधस्तत्र पुरुषा रक्तसम्भवाः समं मातृभेत्युग्रशस्त्रपादादिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरोजिता विवाहरक्तं पुरुषस्ततो जाता सहस्रतः वैष्णवी समरेजेनञ्चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रियतमसुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रयोजयद्व्याप्तं पुराणैर्महासुरैः शक्त्या जघानकौमारी वाराही च दधाजना नाहेश्वरीत्रशूलेन रक्तबीजं महासुरं सजाभिगदया विवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भवे पपातयो वै रक्तोघस्तेनासञ्छतसोऽसुराः तैश्चासुराः सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्टा चण्डिका प्राहदत्तरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं गुरु मच्छस्रवसम्भूतान् रक्तबिन्दून् महासुरान् भक्षयन्ति चरणे तुन्नान् महासुरान् एवमे रक्षयन्तीत्याक्षेण रक्तो गमिष्किति भक्षमाणास्तयाचोग्राणचोत्पत्स्यन्ति चापरे चिक्पादां ददो देवी शूलेनाभिजघानतं मुखेन चालिजगृहे रक्तबीजस्य शोणितं ततो सा वाजघानाधागतयात्र चण्डिकां न चास्यावेदनाञ्चक्रे गदा पातोल्पिकामपि तस्याः तस्य देहात् बहुजुश्रावशोणितं यतस्ततस्तद्भक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तवातान् महासुराः तांश्च खादाथ चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणे रसभिररिष्टिभिः जघानरक्तबीजं नञ्चामुण्डा पेतुशोणितं सपवातमहे पृष्ठे तत्र सङ्गतमाहतः निरक्तस्य महे बालः रक्तबीजो महासुरः ततर्षहर्षमतलमवापुसृतशान् नृपा तेषां मातृगणो जातो नर्ता शृङ्मदोद्धतः जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः जगदम्बार्पणमस्तु ओं नमश्चण्डिकायै राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्रितमाहात्म्यं रक्तबीजविधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते निशुम्भश्चादिगोपनः ऋषिरुवाच चकारकोपमतलं रक्तबीजे निपातिते शुम्भासुरनिशुम्भश्च हते शून्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्युधापन्निशुम्बोधा मुख्यया सुरसेनया तस्याकृतस्तथा पृष्ठे भात्वयोश्च महासुराः सन्दष्टौष्टपटाः क्रुद्धा देवीमुपाजयोः आजगाम महावीर्यशुम्भो स्वबलैर्वृतः निहन्तं चण्डिका कोपात् कृत्वा युद्धं मातृभिः ततो युद्धमदेवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमदेवोग्रं मेघयोरिववर्षतो विच्छेदास्तां क्षरांस्ताभ्यां चण्डिकाश्च सरोत्करैः ताडयामास जाङ्गेषु सुप्रभम् अदारयन्मूर्ध्नसिंहं देव्यावाहनमुत्तमं ताडिदेवाहने देवी क्षप्रेणाशमुत्तमं शुम्भस्याच्युच्छेदचर्मजाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं जिक्षेपदोदरः तामप्यस्य द्विधाचक्रे चक्रेणाभिमुखागतां कोपाद्धमादो निशम्बोधाधोलं जग्रहदानवः आयान्तमुष्टिपातेन देवी तच्चाप्युचूर्णयित् नाविद्यादगधांसो विचिक्षेप चण्डिकां प्रति सोऽपि देव्या त्रिशूलेनाभिन्ना भस्मत्वमागता ततः प्रतिहस्तं दन्तमायन्तं दैत्यपुङ्गम् आहत्य देवी बाणो घेरपातगितभूतले तस्मिन् निवृते भूमौ शुम्भे भीमविक्रमे भ्रातर्गदेव संक्रुद्धः प्रययो हन्तुमम्बिकां सरधस्थस्तदात्युच्चैर्गृहीत परमायुधैः भुजैरिष्टाभिरतुलैर्व्याप्या शेषं बभूनभः तमायान्तं समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुजश्चकारादेव दुःसहं पूरयामास ककुभुवन घण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैश्चाजिदेव महामदैः
पूरयामास गगनं गां तथैव दिरोधः गगनं क्षमताडयत् कराभ्यान्तन्नादेन प्राक्षनास्ति दिरोहिताः अत्तात्तः समशमं शब्दूते जकारः तैशब्दैरसहस्रेषु शुम्भकोपं परञ्जयो दुरात्मोत्तिष्ठदृष्टे दिव्याजहाराम्बिकायदा तदा जयत्य भेदं देवैराकार्दं स्थितेः आयान् देवन्हे कोटाभासानिरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तलोकत्रयान्तरं निर्घान्तनस्सुनोघोरोजितवान् अवनेपदे शुम्भमुक्ताञ्छरान् देवी शुम्भस्तस्प्रहिताञ्छरान् उच्छेदस्वशरेरुग्रैश्यतरोदसहस्रशः ततः सा चण्डिका कृता शूलेनाभिजघानतं सतदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजगामक दर्जेश्वरः चक्रायुधेन द्वितीयच्छादयामास चण्डिकां ततो भगवती कृता दुर्गार्तिनाशिनी इच्छेदतानि चक्राणि स्वसरैः सायकांशतान् ततो निशुम्भः वेगेन गदामादाय चण्डिकाम् अभ्यधावतवैहन्तुं दैत्यसेना समावृतः एवादगदाञ्चिच्छेदचण्डिका खड्गेन सितधारेण सत्शूलं समाददे शूलहस्तं समायां तन्निशुम्भमरिवर्तनं पृथिव्याधशूलेन वेगाध्येन चण्डिका भिन्नस्कितस्य शूलेन हृदयान् निःसृतपरः महाबलो महावीर्यश्चिच्छेद पुरुषावदन्न तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्तदा शिरश्चिच्छेद खड्गेन तदुषा भवतद्भवि ततः सिंहश्च घातोऽग्रं दंष्ट्राक्षुण्णशिरोधरान् त्वं तथा काली शिवदूती तथा परान् कुमारी निर्भिन्ना केशनेजुर्महासुराः इंद्रभूतेन तो ये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराहितुण्डघातेन केचित् चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्या दानवाकृताः वज्रणीन्द्रियहस्ताग्रे विमुक्तेन तथा परे केचित् दिनेशरुचराः केचिन् नष्टा महावाद् भक्षिताश्चापरे काले शिवदूते मृगाधिपैः देवी महात्म्ये नवमः जगदम्बार्पणमस्तु नमश्चिण्डिकायै भ्रातरं प्राणसंहितं हन्यमानं बलञ्जीवशं दुः कृतो ब्रवीतुज बलावलेपात् दुष्टे त्वं मातृगे गर्वमावः न्यासाम्बलमाश्रित्य युध्यसे यातिमानिनी देव्युवाच एकैवाहन्यगत्यत्र द्वितीया काममापरा पश्येतादुष्टमय्ये विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो प्रमुखालयं देव्यास्तनौजक्वरेकैवासीत् तदाम्बिका देव्युवाच अहं विभूत्या बहुभिरूपैर्गताश्चिता तत्संहृतं मयैकै वितिष्ठाम्याजौ स्थिरो भव ऋषिर्वाच ततः प्रभवृते देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानां सुराणां च दारुणं शरवर्षेषुतैश्चस्त्रैस्तदास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूय सर्वलोकभयङ्करं दिव्यान्यस्त्राणि धृतमुजयान्यधाम्बिका बभञ्जदानयज्ञेन्द्रस्तत्प्रति घातकर्तृभिः मुक्तानि दिव्यानि परमेश्वरी बभञ्जलेन एवोग्रहङ्कारोच्चारणादिभिः ततश्रदेवीमाच्छादयितसूद्रः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुर्दैत्येन्द्रस्तदा शक्तिमधादते छेददेवी चक्रेण दामप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानवत् अभ्यधावतां देवीं दैत्यानामधिवेश्वरः तस्यावतत एवासो खड्गञ्चिच्छेदचण्डिका धनुर्मुक्तैश्रुतैर्बाणैः चर्मचार्ककरामलं हताश्वसदादित्यश्चन्नधन्दाविचारति जग्रामुद्गरङ्गरम्बिका निधनोद्यतः इच्छेदापदस्यामुद्गरन्निहदैश्चरैः तदाभ्योभ्यधावतामुष्टिमिद्युम्य वेगवान् समुष्टिं वादयामास हृदये दैत्यपुङ्गवः देव्याः सञ्जापिता देवी तलेनोरस्किताडयत् तलप्रहाराभेदवातमहीतरे सदैत्यराजः सहसा पुनरेव तदोच्युतः उत्पत्य च प्रगृह्योच्चेत् देवीं गगनमास्थितः युधे तेन चण्डिका वियुद्धं खेतदादैत्यश्चण्डिका च परस्परं चक्रसप्रथमं सिद्धमुनिविस्मयकारकं ततो युद्धं उचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमद्यम्यवेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायां तन्ततो देवी सर्वदैत्यजनेश्वरं जगत्याम्बादयामासा शूलेन वक्षति सकदादुःपवादोर्यां देवी शूलाग्रेक्षतः चालयन् सकलां साध्य जगत्स्वास्थ्यमदेवाभा निर्मलञ्जा भवन्नभा उत्पादमेघाः सोल्का ये प्रागा संस्थेषमञ्जयोः सरितमार्गवाहिन्यस्तदा संस्तत्रपातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवर्णयते तस्मिन् गन्धर्वा ललितञ्जगो अवादेवस्तदैवान्येनान्द्रदश्चाप्सरोगणाः पुण्यस्तधा वाता सुप्रभो भूर्दिवाकरः जज्जुलश्चाग्नयश्चान्ताः शान्तादिग्नितस्वनाः जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः इंद्रेन्द्रापुरावह्ने पुरोगमास्तां कात्यायनीं दुष्टवरिष्ठलाभात् विकाशभक्त्राब्जविकाशिदाशाः देवी प्रपन्नार्थ हरे प्रसीदा प्रसीदमातर्जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं तमेश्वरी देवचराचरस्य
आधारभूता जगतस्तमेका महेश्वरूपेण गतस्थितासि अपामस्वरूपस्तया त्वये तदाप्यायते कृत्सनमलङ्घ्यवीर्ये तं वैष्णवे शक्तिरनन्तवीर्या विश्वस्य बीजं परमाशिमाय सम्मोहितं देवी संस्तमे तत्त्वं वै प्रसन्ना भुवमुक्तिहेतुः विद्याः समस्तास्तवदे विभेदाः श्रियः समस्ताः सकला जगत्सु तयैकया पूरितमम्बये तत्काते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी भुक्तिमुक्तिप्रदायिनी संस्तुता एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये सर्वार्धसाधिके शरण्ये त्र्यम्बिके गौरि नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी नारायणि नमोऽस्तुते शरणागत दीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणी कौशाम्भाक्षरिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी महेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महारक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे धमुष्ट्रोद्धृतवसुन्धरे वराहरूपेण शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यानुकृतोद्यमे त्रैलोक्यत्राणदहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रणयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणि नमोऽस्तुते शिवदूते स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमधने नारायणि नमोऽस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वतिवरे भूतिभाभ्रविदांसि निगदे त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेदे सर्वशक्तिसमन्विते दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पावनः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमसेदासुरसोदनं त्रिशूलं पातनो भीतेर्भद्रकाली नमोऽस्तुते हेनस्तेत्किदेजांसि स्वनेना पूर्वया जगत् सा घण्टापातनो देवी पापेभ्यो न सुतानि वा असुरासृग्वसापङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गोबोधो चण्डिकेत्तान्नता वयं रोगानशेषानपि हंसदुष्टादाशकामान् सकलानभीष्टान् तामाश्रितानान्न विपन्नराणां तामाश्रिताख्याश्रहितां प्रयान्ति एतत्कृतं यत्कथनन्दयात्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्मूर्तिं कृत्ताम्बिके तत्र करोजगान्या विद्यासु शास्त्रेषु विवेकदीपेष्वात्येषु वाक्येषु जगात्वदन्या ममत्तगर्तेति महान्धकारे बिभ्रामयत्येतदेव विश्वं रक्षांसि यत्रोऽग्रभिशासना गायत्रारयो दस्यबलानि यत्र दावानलो यत्र ददाभ्यमध्ये तत्र स्थिता त्वं परिवाज विश्वं विश्वेश्वरी त्वं परिवाज विश्वं विश्वात्मिका धारकसीति विश्वं विश्वेशवन्द्या भवते भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परिपालनोर्भीतेर्नित्यं यथा सुरवधा सुधनेव सत्यः पापानि सर्वजगदां प्रशमन्नयादुत्पातवाक्जनितां समोपसर्गान् प्रणदानां प्रसीदत्वं देवी विश्वात्यहारिणी त्रैलोक्यवासनामीड्य लोकानां वरदा भव देव्युवाचा वरदाहं सुरगणा परं यन्मनसेच्छदा तं वरणध्वं प्रयच्छामि जगदामुपकारकं देवाहूचुः सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी अस्मद्वैरिविनाशनं देव्युवाचा वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरो नन्दगोपगृहे जातायुषोदा गर्भसम्भव ततस्थो नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्युतरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्याम वै प्रयुक्तांश्च दानवान् भक्षयन्त्यांश्चिदानुग्रहान् वै प्रयुक्तान् महासुरान् रक्तादन्ता भविष्यन्ते दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मत्यलोके च मानवाः स्तवन्तो व्याहरिष्यन्ते सततं रक्तदन्तिकां भूयस्य वार्षिक्यामनावृष्ट्यामनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निज ततस्य तेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्तमनुजास्यदाक्षयमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः धरिष्यामि प्राणधारकैः शाकम्भरेति विख्यातं तदा यास्याम्यहं भवे तत्रैव जगदित्यामे दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां शिक्षमयित्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानं रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति उदाहरणाख्यस्त्रैलोक्ये महाबाधाङ्गर्ये तदाहं भ्रामरं रूपं कृत्वा सङ्ख्ययुक्तं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीति च मां लोकाः स्तोष्यन्ति सर्वदा
इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरिसंक्षयम्। मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये एकादशः। जगदम्बार्पणमस्तु। ओं नमश्चण्डिकायै वामनित्योऽस्तु श्रुते समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यहं जयं मधुकैटभनाशिं च महितासुरघातनं कीर्तयिष्यन्ति एतद्वद्वदं समरशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्योत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोद्धानजापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुदानभयं तस्यां दस्युतवानराजतः न शस्त्रानलताजौघात् कदाचित् सम्भविष्यति तस्मान्मयतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परमस्वस्येयनं हि तद् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं शमयेन्मम यत्रेतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं नत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममेतच्चरितमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतं प्रतीच्छिष्याम्यहं प्रीत्या वह्नेहोमं तथा कृतं महापूजा क्रियते याजवार्षिके तस्यान्मये तन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्यामुत्प्रसादेन भविष्यति संरजः श्रद्धा ममे तन्माहात्म्यं तथोत्तत्ते शुभः पृथक् पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संख्यं यान्ति कल्याणं जोपपद्यते नन्दते च बलं सामाहात्म्यं मम शृण्वतां शान्तिकर्मण सर्वत्र तथा स्वप्नदर्शने ग्रहपीडासु जोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाश्रमण्यान्ति ग्रहपीडास्य दारुणाः दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाविभूतानां बालानां शान्तिकारकं सङ्घातभेदे चन्द्रनां मैत्रीकरणोत्तमं दुर्वृत्तानां शेषानां बलहानिकरं वरं रक्षोभूतपिशाचानां भटनादेवनाशनं सर्वं ममेतन्माहात्म्यं मम सान्निध्यकारणं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः मित्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैः विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे कृगिदेशास्मिन् सकृत्सुचिरिते आरोग्यं मृगच्छते रक्षाङ्गरद्भूतेभ्यो जन्मनां कीर्तनं मम युद्धे चिरजन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैकृतं भयं वंशान्न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणाश्च कृताश्चास्तु प्रेच्छन्त्रिभामतिम् अरण्ये प्रान्तरे वा पितावाग्निपरिवारितः दस्युभिर्वावृतशून्ये गृहीता वापिशत्रुभिः सिंहव्याघ्राणयातो वावने वावनहस्तिभिः राज्ञाकृत्येन जाज्ञप्तो बद्धे बन्धगतोऽपि वा आघूर्णितो वा बाधेन स्थितः पूते महोर्णवे तत्सजापिषत्तुले सुसङ्ग्रामे भृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममेतच्चरितं नरोमुच्येतसङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव प्रायन्ते स्मरतश्चरितं मम इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयता तेऽपि देवानिरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रर्विनिहितारयः दैत्यास्य देव्या निहते शुम्भे देवरिपौयुधि जगद्विध्वंसके तस्मिन् महोग्रे तलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययोः एवं भगवती देवी सानित्यापि पुनः पुनः सम्भोज कुरुते भूपाजगतः परिपालनं तये तन्मोक्यते विश्वं सैव विश्वं प्रचोदयते महाकाल्या महाकाले महामारी स्वरूपया शैवकाले महामारी शैवदृष्टिर्भवत्यजा तिजङ्करोति भूतानां शैवकाले सनातने भवकालेन्द्रणां शैव लक्ष्मीर्वृद्धे प्रदागृहे शैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धोपगन्धादिभिस्तदा ददादिवित्तं पुत्रां सुमतिं धर्मे गतिं शुभां। जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये द्वादशः। जगदम्बार्पणमस्तु। गोपदेवी माहात्म्योत्तमम् एवं प्रभावा सा देवेयेदं धार्गिते जगत् विद्या तथैव क्रियते जगद्विष्णुमादया तया त्वमेव वैश्यश्च तदेवान्ये विवेकिनः मोक्यं ते मोहितास्यैव मोहमेष्किन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वासुररथनराधिपः प्रणिपत्य महाभागं तं ऋषिं संसितव्रतं निर्विण्णोतिमत्वेन राज्यापहरणेन च जगाम सत्यस्तपसेषु महामुने सन्दर्शनार्थमम्बाया नदी पुलिनसंस्थितः तदवैश्यस्तपस्तेवे देवे सोक्तं परं जपन् तौ तस्मिन् पुलिने देव्या कृत्ता मूर्तिं महीमयीम् अर्हणाञ्चक्रतस्तस्या पुष्पधूपाग्निदर्पणैः निराहारो यदाहारो तन्मनस्कौ समाहितो दददुस्तो बलिञ्चैव न जगात्रासृगक्षतम् एवं समाराधयतो स्त्रिभिर्वर्षैर्कितात्मनो
अत्रे प्रत्यक्षं प्राहचण्डिका देव्युवाच यत्राध्यदेत्तया भवत्तया च कुलनन्दन मत्तस्तत्राप्यतां सर्वं परिदुष्टा ददामि तत् मार्कण्डेय उवाच ततो वप्रेन्द्रपो राज्यमभिभ्रमस्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वप्रेन्द्रविण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम् देव्युवाच स्वल्पेरहोभिर्नृपते स्वं राज्यं प्राप्स्यसे भवान् हत्तारिपूर्णस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको भवान् भविष्यति वैश्यवर्गत्वया यश्च वरोस्मत्वाभिवाञ्छतः तं प्रयच्छामि संसिद्ध्येतव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्तारयोर्देवि यथाभिलषितं वरं बभूवान्तर्हिता सत्यो भक्त्यादाभ्यामभिक्तता एवं देव्या वरं लब्धा सुरदा क्षत्रियर्षभः सूर्याज्जन्मसमासात् यसावर्णद्भविता मनोः क्लीं ओं जगदम्बार्पणं सावर्णिके मन्त्रे देवी माहात्म्ये त्रयोदशः जगदम्बार्पणमस्तु नमो देव्यै महादेव्यै शिवायै सदनमः।